అందరికి శ్రీమాత్రడ మహా సౌందలహరిలోని అరవై ఏడవ శ్లోకం చదువుతున్నాను వినండి కరాగ్రీనా స్పృష్టం గిరిసల గిరీశ ముహురధర కులతయ కరగ్రాహ్యం శంభో ముఖ ముకుర వృంతం గిరిసు कतम का कारम भ्रूम तव चुभुकमौपम्यरहित कराग्रेना स्पृष्ठ तुहिन गिरीना वत्सलतया कराग्रीना स्पृष्ट तुहिन गिरीना वत्सलतया कराग्रेणा स्पृष्टम् तुहिन गिरिनावत्सलतया कराग्रेणा स्पृष्टम् तुहिन गिरिनावत्सलतया गिरीशेनोदस्थम् मुहुरधर पानाकुलतया गिरीशेनोदस्तम् मुहुरधरपानाकुलतया गिरीशेनोदस्तम् मुहुरधरपानाकुलतया गिरीशेनोदस्तम् मुहुरधरपानाकुलतया पराग्राह्यं शम्भोः मुखमुकुर वृन्दम् गिरिसुते करग्राह्यं शम्भोः मुखमुकुरवृन्तं गिरिसुते करग्राह्यं शम्भोः मुखमुकुरवृन्तं गिरिसुते करग्राह्यं शम्भोः मुखमुकुरवृन्तं गिरिसुते कथं कारं भ्रूमः तव मौपम्य मौपम्यरहितम् कथं कारं भ्रूमः तव चुभुकमौपम्यरहितं कथं कारं भ्रूमः तव चुभुकमौपम्यरहितं कथं कारं भ्रूमः तव चुभुकमौपम्यरहितं पराघ्रीणास्पृष्टम् तुहि न वत्सलतया गिरीशेनोधस्तम् मुहुरधरपानाकुलतया करग्राह्यं शम्भोः मुखमुकुरवृन्दम् गिरिसुते कथंकारं रोमः तव चुबुकमौपम्यरहितम्